नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद मेल्पत्तूर् नारायण भट्टवादेन विरचितात् श्रीमन्नारायणीयात् ब्रह्मणः तपसः वैकुण्ठदर्शनं च इति सप्तमदशकात् समुद्धृतः द्वितीयः श्लोकः। अहम् आदौ श्लोकमिमं पठामि, भवन्तः शृण्वन्तु। सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्थस्थिवान् तावत्त्वं जगदां पदे तपतपेत्येवं हि वैहायसीं वाणीमेनमहिश्रवः श्रुतिसुखां कुर्वन्स्तवप्रेरणाम्। अथ श्लोकस्य पदच्छेदः। सः अयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खलु अनवाप्य विश्वविषयं चिन्ताकुलः तस्थिवान् तावद् त्वं जगदां पदे तप तप इति एवं हि वैहायसीं वाणीं येनम् अशिश्रवः श्रुतिसुखां कुर्वन् तव प्रेरणाम्। अथ श्लोकस्य अस्य अन्वयः। सः अयं विश्वविसर्गदत्तहृदयः स्वयं सम्पश्यमानः विश्वविषयं बोधम् अनवाप्य चिन्ताकुलः तस्थिवान् खलु। हे जगदां पदे तावद् त्वं तव प्रेरणां कुर्वन् तप तप इति एवं श्रुतिसुखां वैहायसीं वाणीं येनम् अशिश्रवः। अनन्तरं श्लोकस्य अस्य सारांशः अहं पठामि। प्रपञ्चसृष्टौ अत्यन्तम् उत्सुकः भूत्वा हिरण्यगर्भः स्वयं पर्यालोचयन्नपि विश्वस्वरूपविषयं विजानन् चिन्ताकुलः आसीत्। तदा भवान् हिरण्यगर्भं तपसः प्रेरणार्थं तव तप इति अशरीरवाणीं पुनः पुनः श्रावयामास। धन्यवादः।